ईपीजी पाठशालायै सर्वेभ्यः स्वागतम्। अहं राष्ट्रीयसंस्कृतसंस्थानस्य राजीव गांधी परिसरे व्याकरणविभागे आचार्यः अस्मि। मम नाम CSSN मूर्ति अस्ति। सम्प्रति परिभाषेन्दुशेखरे क्वचिदपवादविषयेऽपि उत्सर्गः अभिनिविशते इति परिभाषाम् आश्रित्य पाठः प्रचलति। अत्र मुख्यांशाः एते सन्ति। अपवादशब्दस्य अर्थविमर्शः, परिभाषायाः अर्थविवरणं, गुणोयङ्लुकोः इति सूत्रभाष्यविचारः, इकोझल् इति सूत्रभाष्यविचारः, बाध्यसामान्यचिन्ता बाध्यविशेषचिन्तयोः विचारः अत्र प्रस्तूयन्ते। पूर्वस्मिन् पाठे येन नाप्राप्ते यो विधिरारभ्यते सतस्य बाधको भवति इति परिभाषा विचारिता। तत्र उत्सर्गशास्त्रम् अपवादशास्त्रम् इति द्वे शास्त्रे प्रायः शास्त्रे स्तः। आद्गुणः इति शास्त्रम् उत्सर्गशास्त्रम्, वृद्धिरेचि इति शास्त्रम् अपवादशास्त्रम् इति च ज्ञातम्। आद्गुणः इति उत्सर्गशास्त्रं कथं भवति इति चेत् अच्सामान्ये परे अकारस्य गुणः विहितः, येचि परे अकारस्य वृद्धिः विहिता। अतः अक्षु एजपि अस्त्येव। अतः यत्र यत्र वृद्धिः प्राप्नोति तत्र सर्वत्र गुणः प्राप्नोत्येव। गुण अविषयत्वं वृद्धिशास्त्रस्य कुत्रापि न लभ्यते एव। तर्हि सर्वत्र यदि गुण एव प्रवर्तेत, नाम कृष्ण एकत्वम् इत्यादि स्थलेष्वपि यदि गुण एव प्रवर्तेत तर्हि वृद्धिशास्त्रं सुतरां निर्वकाशं भवति। अतः अपवादशास्त्रस्य प्रथमतः अवकाशं कल्पयित्वा तदतिरिक्तस्थले एव उत्सर्गशास्त्रं प्रवर्तते इति निश्चयः कर्तव्यः। एवमेव कर्मण्येनु आतोनुपसर्गे कः इति द्वयोः शास्त्रयोः विषये कर्मण्येनु इति शास्त्रस्य अप्राप्तिस्थले आतोनुपसर्गे कः इति सूत्रस्य चारितार्थ्यं वक्तुं न शक्यते। अतः अपवादशास्त्र विषयं परित्यज्य तद्भिन्नस्थले एव उत्सर्गशास्त्रस्य प्रवृत्तिः वक्तव्या इति। इदानीम् अत्र क्वचित् स्थले अपवाद अनन्तरम् उत्सर्गस्य प्राप्तिः न भवति। यथा आद्गुणः वृद्धिरेचि इति सूत्राणां विषये परिशीलयामश्चेत् वृद्धिरेचि इति शास्त्रम् अपवादशास्त्रम्। अपवादशास्त्रं कृष्ण एकत्वम् इत्यत्र अपवादशास्त्रं प्रवर्तते। अपवादशास्त्रप्रवृत्त्यनन्तरम् उत्सर्गस्य प्राप्तिः नास्ति। कृष्णैकत्वम् इति जातम् इदानीम्, अतः तत्र पुनः उत्सर्गस्य प्राप्तिः नास्ति। एवमेव गोदः इत्यत्रापि आतोनुपसर्गे कः इति यदा कप्रत्ययः कृतः ततः परम् उत्सर्गस्य अण्प्रत्ययस्य प्राप्तिः नास्त्येव। अतः सामान्यतः अपवादशास्त्रस्य प्रवृत्ति अनन्तरम् उत्सर्गशास्त्रस्य प्रवृत्तिः
न भवति। परं पूर्वस्मिन् पाठे एव प्रदर्शितं प्रथमद्विर्वचन द्वितीयद्विर्वचनयोः विषये उत्सर्गस्य प्राप्तिः अस्ति। अपवादप्रवृत्ति अनन्तरमपि उत्सर्गस्य प्राप्तिः अस्ति। अतः इदानीम् अपवादशास्त्र अनन्तरम् उत्सर्गस्य प्राप्तिरेव न भवति भो। अथवा सर्वत्र अपवादशास्त्र प्रवृत्ति अनन्तरम् उत्सर्गशास्त्रस्य प्रवृत्तिः भवति इति वा वक्तुं न शक्यते। एवं रीत्या इदानीं संशयः उत्पन्नः। तर्हि किं कर्तव्यं, कथं वा वक्तव्यम् इति विषये इदानीं परिशील्यते। प्रथमतः इदानीम् अपवादशास्त्र अनन्तरम् उत्सर्गशास्त्रस्य प्रवृत्तिः कुत्रापि अस्ति वा इति चेत् इदानीं वयं रमायाम् इति रूपविषये परिशीलयामश्चेत् रमा इति आकारान्तः स्त्रीलिङ्गः शब्दः अस्ति। तस्य सप्तमी एकवचने ङिप्रत्यये रमा ङि इति स्थिते अत्र याडापः इत्यनेन याट् कृतम्। आपः परस्य ङिद्वचनस्य याट् स्यात् इत्यनेन याडागमः कृतः। ङेरां नद्यां नीभ्यः इत्यनेन ङेः आमादेशः, आमादेशे रमायाम् इति रूपं साधितम्। अत्र एवं स्थितिः अस्ति, रमा ङि इत्यवस्थायां याडापः इत्यनेन आपः परस्य ङिद्वचनस्य याट् स्यात् इत्यनेन याडागमः प्राप्नोति। अयञ्च याडागमः उत्सर्गः। ङेरां नद्यां नीभ्यः इत्यनेन ङेः आम् प्राप्नोति। स च आम् अपवादः अस्ति। नद्यन्तात् आबन्ताच्च परस्य नीशब्दाच्च परस्य ङेः आम् स्यात् इति विशिष्य ङेः विधानात् आम् शास्त्रम् अपवादशास्त्रं भवति। इदानीम् अत्र किं कृतं, प्रथमतः ङेरां नद्यां नीभ्यः इत्यनेन अपवादशास्त्रं प्रवर्तते। अपवादशास्त्र अनन्तरम् आमः स्थानिवद्भावेन ङिशब्दत्वबुद्ध्या याडापः इत्यनेन उत्सर्गशास्त्रं याट् प्रवर्तते। अतः रमायाम् इति रूपं भवति। इदानीम् अत्र अपवादशास्त्र अनन्तरम् उत्सर्गशास्त्रमपि अत्र प्रवर्तते। तर्हि अत्र कथं, यदि एवं न अपवादशास्त्रानन्तरम् उत्सर्गशास्त्रं न प्रवर्तते इति यदि कथयामश्चेत् रमायाम् इति रूपं न सिद्ध्यति। अतः अपवादशास्त्रानन्तरम् उत्सर्गशास्त्रमपि प्रवर्तते एव इति अङ्गीकर्तव्यम्। परम् अपवादशास्त्रानन्तरम् उत्सर्गशास्त्रस्य प्रवृत्तिः अस्ति चेदपि यथा ब्राह्मणेभ्यो ददीयतां तक्रं कौण्डिन्याय इत्यत्र ददिदानं प्रसक्तं, तथापि ददिदानं न क्रियते खलु। अतः अत्र कथम् इति संशयः। अनन्तरं पचेयुः इति रूपं परिशीलयामश्चेत् अत्र एवमस्ति स्थितिः। डुपचष् पाके इति धातुः। तस्मात् विधिलिङ्गि प्रथमपुरुष बहुवचनं पचेयुः इति रूपं भवति। अत्र पच धातोः विधिलिङ् लकारे प्रथमपुरुष बहुवचने जस् प्रत्यये तस्य उषादेशे कर्तरि शपि इत्यनेन शपि पचा उस् यासुट् परस्मैपदेषु उदात्तो ङिच्च
इत्यनेन लिङ्गः यासुडागमः यासु टु टित् टित्वात् आद्यवयवत्वेन आगच्छति प्रत्ययस्य पच यास् इस् इति स्थिते इदानीम् अतो दीर्घो यै अदन्तस्याङ्गस्य दीर्घस्यात् ययादौ सार्वधातुके परे विधिलिङ् लकारः सार्वधातुकलकारः भवति अतः ययादि सार्वधातुकपरकत्वात् पच इत्यत्र अकारस्य दीर्घः प्राप्नोति अतो येयः अतः परस्य सार्वधातुकावयवस्य या इत्यस्य ई स्यात् इत्यनेन ई आदेशः प्राप्नोति अतो दीर्घो यै इति सूत्रं सामान्यसूत्रं कारणं ई आदेश अप्राप्तिस्थले पचामि पचावः पचामः इत्यादि स्थलेषु अतो दीर्घो यै इति सूत्रं चरितार्थमस्ति अतः तच्च सूत्रम् उत्सर्गसूत्रं भवति ई आदेशः अपवादसूत्रं भवति अपवादत्वात् ई आदेशे सति पचेयु उस् पचेयुस् ऋत्वे विसर्गे पचेयुः इति रूपं साधितम् अत्र अपवाद ई आदेश अनन्तरम् उत्सर्गशास्त्रम् अतो दीर्घो इति दीर्घः न प्रवर्तते अतः अपवादशास्त्र अनन्तरम् उत्सर्गशास्त्रं सर्वत्र प्रवर्तते इति वक्तुं न शक्यते परम् अपवादशास्त्रानन्तरम् उत्सर्गशास्त्रं न प्रवर्तते इत्यपि वक्तुं न शक्यते यथा ब्राह्मणाः भोज्यन्तां माठरकौण्डिन्यौ परिवेविषाताम् इति एकः न्यायः अस्ति माठरकौण्डिन्यौ यद्यपि ब्राह्मणौ तयोः परिवेषणमेव दत्तम् अतः परिवेषण अनन्तरं यदि तयोः भोजनापेक्षा अस्ति चेत् भोक्त्वा गच्छन्ति अन्यथा तेषां परिवेषणमेव कार्यं भवति अतः इदानीं प्रकृते अपवाद अनन्तरम् उत्सर्गशास्त्रं सर्वत्र प्रवर्तते इति वक्तुं न शक्यते सर्वत्र न प्रवर्तते इति वक्तुं न शक्यते एवं सङ्कटस्थितिः इदानीं शास्त्रे उत्पन्ना तस्मिन् समये इयं परिभाषा आरब्धा क्वचिदपवादविषयेऽपि उत्सर्गो अभिनिविशते इति परिभाषायाः स्वरूपम् क्वचित् अपवादविषयेऽपि उत्सर्गः अभिनिविशते अभिनिविशते इत्यस्य अर्थः अग्रे उच्यते अत्र परिभाषायाम् अपवादशब्दः अस्ति अपवादशब्दः पूर्वोक्तरीत्या येन न प्राप्ते यो विधिरारभ्यते सतस्य बाधको भवति इति परिभाषया बोधितः न अत्र अपवादशब्दः लक्षणया बाधकपरः अतः क्वचित् अपवादविषयेऽपि उत्सर्गस्य प्रवृत्तिः भवति उत्सर्गस्य प्रवृत्तिः क्वचित् स्थलेषु भवत्येव इति अतः प्रकृते किं जातं रमायाम् इत्यत्र अपवादविषय अनन्तरम् उत्सर्गशास्त्रस्य याडागमस्य प्राप्तियोग्यता अस्ति अतः याट् प्रवर्तते क्वचिदिति कथनात् अत्र पचेयुः इत्यत्र ई आदेश अनन्तरं दीर्घः न भवति निमित्ताभावात् अत्र यद्यपि बाधकत्वं परनित्यादि साधारणं तथापि निरवकाशत्वेन बाधके बाधकशब्दस्य योगरूढिः रूढ्या व्यवहारः निरवकाशत्वे बाधकशब्दस्य योगरूढ्या व्यवहारः अतः रमायाम् इत्यत्र आंशास्त्रं बाधकशास्त्रं भवति
अतः आम् प्रवृत्त्यनन्तरं याट् शास्त्रस्य प्रवृत्तिः भवति। परिभाषायामेव क्वचित् इति कथनात् इयादेशशास्त्रम् अपवादशास्त्रं भवति, अतः तदनन्तरं दीर्घः न भवति, अतः पचेयुः इत्यत्र दीर्घः न भवति। एवञ्च क्वचित् स्थले अपवादप्रवृत्त्यनन्तरम् उत्सर्गशास्त्रस्य प्रवृत्तिः भवति चेत् तत्र अपवादशब्दः बाधकपरः। यत्र अपवादशास्त्र अनन्तरम् उत्सर्गशास्त्रं न प्रवर्तते तादृशेषु स्थलेषु विद्यमानः अपवादशब्दः अपवादपरः इति शास्त्रकाराणां निर्णयः। अत्र च इदानीं भवता किमुच्यते, अपवादशब्द एव एकत्र बाधकपरः, अपवादशब्दः अत्र अपवादपरः इत्युच्यते। एवं रीत्या कथने किमपि प्रमाणमस्ति वा इति। अस्ति एव भो, गुणोऽयं लुकोः इति सूत्रस्थं भाष्यम् अस्माकं प्रमाणमस्ति। तत्र एवमुक्तम्, अभ्यासविकारेषु अपवादाः उत्सर्गान्न बाधन्ते अजीगणत्। अत्र गणेरीत्वम् अपवादत्वात् धलादिशेषं बाधते, शेषं न बाधते, किं तर्हि अनवकाशत्वात् इति। अजीगणत् इति रूपस्य प्रक्रिया द्रष्टव्या। गणधातुः चुरादिगणे अस्ति, अदन्तः गणयति इति लट्रूपं भवति। तस्य लुङ् लकारे प्रथमपुरुष एकवचनम् अजीगणत् इति। गण ई नाम निच्, अतो लोपः इत्यनेन अकारलोपः, गण् ई इति। इदानीं तस्मात् लुङ्लकारे प्रथमपुरुष एकवचने तिप्रत्यये इतश्च इत्यनेन इकारलोपे तु इति भवति। अडागमः अगण् ई तु इति स्थिते इदानीं निसृदृशृभ्यः कर्तरिच्यङ् इत्यनेन लुङ्लकारे चङ् विकरणः आगच्छति। चङि इत्यनेन द्वित्वं, द्वित्वे सति आ गण् गण् ई आत् इति स्थिते अत्र ई च गणः, गणेः अभ्यासस्य ईत्वं स्यात् इत्यनेन अभ्यासस्य ईत्वं प्राप्नोति। हलादिशेषः इत्यनेन अभ्यासस्य आदिः हल् शिष्यते, अन्ये हलः लुप्यन्ते इति हलादिशेषः प्राप्नोति। तदानीं हलादिशेषं कृत्वा अग् अग गण् ई आत् इति जाते। इदानीं ईचगणः इत्यनेन तत्र विद्यमान जकारे विद्यमानस्य अकारस्य इकारे दीर्घोलगोः इत्यनेन दीर्घे, ईचगणः इत्यनेन ईत्वे दीर्घोलगो नावश्यकं दीर्घे, अनन्तरं शुत्वे नेरण्टि इत्यनेन निलोपे अजीगणत् इति रूपं साधितम्। अत्र गणेः ईत्वं प्राप्नोति, हलादिशेषश्च प्राप्नोति। तदानीं भाष्यकारेण उक्तम्, अत्र गणेरीत्वम् अपवादत्वात् हलादिशेषं न बाधते। अपवादत्वात् हलादिशेषं न बाधते भो। यदि अपवादत्वात् बाधते चेत् तदानीं हलादिशेष अनन्तरं ईचगणः इत्यनेन ईत्वं वक्तुमेव न शक्यते। किं तर्हि अनवकाशत्वात्।
अनवकाशत्वात् बाधते। अनवकाशत्वात् बाधते चेत् तदनन्तरमपि उत्सर्गशास्त्रस्य प्रवृत्तिः भवति इति। अतः अनेन किं ज्ञायते? अपवादत्वेन बाधकत्वम् अनवकाशत्वेन बाधकत्वं भिन्नमस्ति भोः इति। अन्यथा न गणेरीत्वम् अपवादत्वात् दलादिशेषं न बाधते किं तर्हि अनवकाशत्वात् इति पृथक् अनवकाशत्वं हेतुत्वेन भाष्यकारेण प्रदर्शितम्। अतः अनवकाशत्वं बाधकत्वम् अन्यत् अपवादत्वेन बाधकत्वम् अन्यत् इति भाष्यकारस्य आशयः। यदि अनवकाशत्वे बाधकेपि अपवादशक्यत्वं पदशक्यत्वं तर्हि येन नाप्राप्ते इति परिभाषे एव सिद्धे तत्र अभ्यासविकारेषु बाध्यवादकभावो नास्ति इति परिभाषान्तरस्वीकारेण समाधानम् असङ्गतं स्यात्। तत्र एवं महान् विचारः तत्र अस्ति। यदा गण् इत्यस्ति तदानीं गण् रूप अभ्यासः अस्ति। यदि तत्र इदानीं हलादिशेषः कृतः तदानीं गण् रूप अभ्यासः एव नास्ति। तदानीं ईचगणः इत्यस्य प्राप्तिरेव नास्ति इति विचार्य अभ्यासविकारेषु बाध्यबाधकभावः नास्ति भोः इति परिभाषान्तरस्वीकारेण भाष्यकाराणां समाधानम् असङ्गतं स्यात्। अतः बाधकेपि अपवादपदशक्यत्वं नास्ति इति। इदानीम् अत्र पूर्वं सामान्यरूपेण उक्तम्, इदानीं विशिष्य तद्विषये विचार्यते। यदा हलादिशेषः कृतः अगण् गण् इ आत् इत्यवस्थायां हलादिशेषः कृतः। हलादिशेषे सति आ ग गण् इ आत् इत्यवस्थायाम् अत्र गकारे गण् रूप अभ्यासत्वम् आनीय तत्र ईचगणः इचनेन ईत्वं वक्तुं शक्यते इति भवता उक्तं। परन्तु तत्र स्थानिवद्भावेन अत्र आनेतुं गकारे गण् रूपाभ्यासत्वम् आनेतुं न शक्यं। कारणम् अभ्यासस्य अनर्थकत्वेन अर्थवती एव स्थानिवद्भावप्रवृत्त्या ईत्वं निरवकाशमेव भवति। तदनन्तरम् ईत्वस्य प्राप्तिरेव नास्ति। गण् रूपाभ्यासस्तु नास्त्येव। अतः ईत्वं निरवकाशमेव भवति। एकदेशविकृतन्यायेनापि गण् रूपाभ्यासत्वम् आनेतुं न शक्यं। पूर्वपक्षिणाम् आशयः एवमस्ति, भवतु स्थानिवद्भावः न भवतु नाम एकदेशविकृतमनन्यवतु इत्यनेन न हलादिशेष अनन्तरं गकारे एव गण् रूपाभ्यासत्वम् आनयामः। यदि चेत् तदपि न। तत्र गण् इति अक्तपरिमाणमस्ति। अक्तपरिमाणग्रहणे नायम् इति ग्रन्थकर्तुः आशयः। अतः स्थानिवद्भावेन वा एकदेशविकृतन्यायेन वा हलादिशेष अनन्तरं गण् रूपाभ्यासत्वम् आनेतुमेव न शक्यते। अतः ईचगणः इति सूत्रं निरवकाशमेव भवति। अतः आ गण् गण् इ आत् इति स्थिते हलादिशेषेण नकारनिवृत्तौ गण् रूपाभ्यास अभावात् ईत्वं निरवकाशं भवति। ईत्वे कृते हलादिशेष इत्यस्य न प्राप्तिः। कारणं तत्र अन्त्यहलेव नास्ति इदानीम्। अतः अभ्यासविकारेषु बाध्यबाधकभावः नास्ति इति अपवादपदघटितेन परिभाषान्तरेण समाहितम्। अतः हलादिशेषे कृते ईचगणः इति सूत्रारम्भसामर्थ्यात् अत्र अस्मिन् सूत्रे अत्र लोपोऽभ्यासस्य इति सूत्रात् अभ्यासस्य इत्यनुवर्तते।
अभ्यासस्य इति गणः इत्यस्य समानाधिकरणविशेषणम् इति कुर्मश्चेत् गण्रूपः अभ्यासः इति भवति। तदानीं गण्रूपाभ्यासस्तु हलादिशेषानन्तरं नास्त्येव। अतः सामानाधिकरण्येन अन्वयः वक्तुम् अत्र न शक्यते। अतः वैधिकरण्येन अन्वयं कृत्वा गण्रूपाभ्याससम्बन्धि अन्त्यस्य इत्वम् इति अर्थः वर्णनीयः। तथा चेत् इदानीं गशब्दस्य गण्रूपसम्बन्धि अभ्यास अन्त्यस्य अभ्यासान्त्यस्तु अस्त्येव खलु। अतः गशब्दस्य ईत्वं भवति। एवं रीत्या अजीगणत् इति ईत्वम् इत्यत्र ईत्वं साधितं। यदि अनवकाशत्वेन बाधकेऽपि अपवादपदशक्यत्वं तर्हि येन नाप्राप्ते यो विधिरारभ्यते स तस्य बाधको भवति इति परिभाषैव अत्र सिद्धे परिभाषान्तरस्वीकारेण तत्समाधानस्य परिभाषान्तरं नाम अभ्यासविकारेषु बाध्यबाधको भावो नास्ति इति परिभाषान्तरस्वीकारेण तत्समाधानस्य असाङ्गत्यं स्यात्। इतः परम् इकोझल् इति सूत्रभाष्यं किञ्चित् परिशीलयामः। इकोझल् इति सूत्रस्य अर्थः एवं वर्तते। इगन्तात् जलादिसन् कित् स्यात्, जलादिसन् कित् स्यात् इति। बुभूषति इत्युदाहरणं। भवितुमिच्छति इत्यर्थे भूधातोः सन्प्रत्यये भूसा इति स्थिते शनिग्रहगुहोश्च इचनेन ग्रहेः गुहेः उगन्ताच्च सनयिन् न स्यात् इचनेन सनः इडागमः निषिद्धः। भूसा इदानीं द्वित्वादिकार्याणि कृतानि। बुभूसा हलादिशेषे बुभूसा इति जाते। इदानीम् अत्र सनः आर्धातकत्वेन सार्वधातुकार्धातुकयोः इचनेन गुणः प्राप्नोति। प्राप्ते इकोझल् इगन्तात् जलादिस्सन् कित् स्यात् इति। बुभू इत्यत्र ऊकारः अस्ति खलु इगन्तः, तस्मात् परत्वेन विद्यमानः जलादिसन् कित् भवति। कित्वात् कीदृच इति निषेधात् सार्वधातुकार्धातुकयोः इच्छनेन गुणः न भवति। सनाद्यन्ता धातवः इच्छनेन धातुसंज्ञायां तिप्रत्यये कर्तरि लटि तिपि शेपि बुभूषति इति रूपं भवति। अत्र युकोझल् इति सूत्रेण कित्वम् उच्यते। अस्य कित्वस्य किं प्रयोजनम् इति चेत् पूर्वमुक्तम्। इकोझल् कित्वम् अस्ति चेत् किङिति चैच्चरेण गुणनिषेधः भवति इति। इदानीम् अत्र कस्मिंश्चित् रूपे चिचीषति इति रूपविषये अत्र एवं चर्चा आरब्धा। चेतुमिच्छति इत्यर्थे ची धातोः सन् प्रत्ययः, सन् प्रत्यये ची सा। इदानीं संज्ञकोः इच्छनेन द्वित्वं प्राप्नोति। अजनगमांसनि इच्छनेन दीर्घः प्राप्नोति। द्वित्वं कृतं। द्वित्वे सति चिचि सा। इदानीम् अलादिशेष अनन्तरं चिचि सा इत्यस्ति। इदानीं ची इत्यस्य सार्वधातुकार्धातुकयोः इच्छनेन गुणः प्राप्नोति। इकोझल् इति सूत्रम् इदानीं नास्ति इति चिन्तयन्तु। तदानीं ची इत्यस्य सार्वधातुकार्धातुकयोः इच्छनेन गुणः प्राप्नोति। उत्तरखण्डे विद्यमान ची इत्यस्य सनः आर्धातकत्वात् सार्वधातुकार्धातुकयोः इच्छनेन गुणः प्राप्नोति। अज्जनगमांसनि इच्छनेन दीर्घः प्राप्नोति। अज्जनगमांसनि इति सूत्रार्थः एवमस्ति। हन्तेः अजादेशगमेश्च दीर्घः स्यात् सनी इति। अजन्त धातुः अस्ति ची, तस्य दीर्घः प्राप्नोति। इदानीं
किं कर्तव्यम् इकोझल् इति इदानीं गुणः कृतश्चेत् तदानीं चे इति भवति तदनन्तरं दीर्घः इति चेत् इदानीमेव दीर्घः अस्ति अनन्तरं दीर्घं कृत्वा किं प्रयोजनम् अतः इकोजल् इति सूत्रं नावश्यकम् अस्तु प्रथमतः दीर्घः प्रवर्तते दीर्घानन्तरं गुणः प्रवर्तते इति चेत् दीर्घे ह्रस्वस्य वा गुणः दीर्घस्य वा गुणः एकार एव भवति तदा चेत् दीर्घविधानं व्यर्थम् इति आशङ्क्य अध्यनेति दीर्घेण गुणोत्तरं फलाभावेन अनवकाशत्वात् गुणे बाधिते दीर्घोत्तरं गुणः स्यात् इत्युक्तम् अध्यनेति दीर्घेण अध्यनगमांसनि इत्यनेन यदि दीर्घः कृतश्चेत् तदानीं ततः परं गुणः गुणकार्यं प्रवर्तते चेत् तदानीम् अध्यनगमांसनि इति दीर्घस्य किं प्रयोजनं फलाभावेन अनवकाशत्वात् गुणे बाधिते अध्यनगमांसनि इति दीर्घः अनवकाशः भवति अनवकाशत्वात् गुणे बाधिते दीर्घोत्तरं गुणः स्यात् दीर्घ अनन्तरं गुणः स्यात् गुणकार्यं स्यात् इत्युक्तम् इदानीम् अत्र परिशीलयामश्चेत् गुणस्य दीर्घस्य च तत्र बाध्यबाधकभावः विचारितः दीर्घोत्तरं गुणः स्यात् इति दीर्घ अनन्तरं गुणः प्राप्नोति इत्युच्यते अतः अपवादशास्त्रप्रवृत्ति अनन्तरम् उत्सर्गशास्त्रस्य प्रवृत्तिः प्रदर्श्यते इति अनेन भाष्येण ज्ञायते सुतराम् अध्यनगमांसनि इति सूत्रेण विहित दीर्घस्य चारितार्ध्यं नास्ति इति वक्तुं न शक्यते कारणम् अन्यत्र अध्यनगमांसनि इति अपवादशास्त्रस्य चारितार्ध्यम् अस्ति यथा मित्सति इति रूपविषये तत्र डुमी प्रक्षेपणे इति धातोः कर्मणः समानकर्तृकादिच्छायां वा इत्यनेन सन्प्रत्ययः सन्प्रत्यये मि सा इति स्थिते इदानीम् अध्यनगमांसनि इत्यनेन दीर्घे मी इति भवति इदानीं मीरूपत्वात् सनि मीमा घूर्रभलभशकपतपदाम् अचैस् इति सूत्रे मी ग्रहणेन अस्य ग्रहणं भवति अस्य ग्रहणात् अत्र इदादेशः भवति अत्र लोपोऽभ्यासस्य इत्यनेन अभ्यासलोपे मित्सति इति रूपं सिद्ध्यति अतः अध्यनगमांसनि इति सूत्रस्य अत्र चारितार्थ्यमस्ति अतः चारितार्थ्यम् अनवकाशत्वेन न चारितार्थ्यमस्ति चेदपि तस्य बाधकत्वम् उक्तम् अत्र अपवादप्रवृत्त्युत्तरमपि गुणे प्राप्ते अपवादशास्त्र इकोझल् अपवादशास्त्र दीर्घप्रवृत्त्युत्तरमपि अपवादशास्त्र दीर्घ अध्यनगमांसनीति दीर्घप्रवृत्त्युत्तरमपि गुणः प्राप्नोति गुणे प्राप्ते तत्र गुणवारणार्थम् इकोझल् इत्यनेन कित्वम् अन्यथा अपवादशास्त्रप्रवृत्त्यनन्तरम् उत्सर्गशास्त्रमेव न प्रवर्तते चेत् तदानीं गुणस्य प्राप्तेरेव अभावेन तत्र गुणवारणार्थं क्रियमाणम् इकोझल् इति कित्वं व्यर्थं स्यात् अतः अनेन किं ज्ञायते इति चेत् अपवादशास्त्रप्रवृत्त्यनन्तरमपि उत्सर्गशास्त्रं प्रवर्तते एव अत एव इकोझल् इति सूत्रम् आवश्यकम् अन्यथा सूत्रस्य आवश्यकता एव न स्यात् अत्र
अयमेकः विशिष्टः विचारः वर्तते। प्रत्ययविधायके उत्सर्गापवादयोः विषये एव प्रवर्तते इति केचन वदन्ति। प्रत्ययविधायके उत्सर्गापवादयोः विषये प्रवर्तते इति केचन वदन्ति। तत्र ते प्रमाणमपि प्रदर्शयन्ति। एवं काञ्चनी इति रूपसिद्धिः भवति इति। अत्र काञ्चनस्य विकारः इत्यर्थे तस्य विकारः इत्यनेन अण् प्रत्ययः। अण् प्रत्यये काञ्चन अ इति स्थिते यस्येति लोपः तद्धितेष्वचामादेः इत्यनेन आदिवृद्धिः काञ्चन इति भवति। इदानीम् अनन्तत्वात् डिढ्ढाण इत्यनेन ङीप् ङीपिशति काञ्चनी इति रूपं भवति। अत्र तस्य विकारः इति सूत्रेण विधीयमानः अण् प्रत्ययः उत्सर्गः अस्ति। तस्य अपवादसूत्रमस्ति नित्यं वृद्धशरादिभ्यः इति। वृद्धेभ्यः शरादिगणपठितेभ्यः नित्यं मयट् प्रत्ययः विहितः। अतः मयट् प्रत्ययः अत्र उत्सर्गं बाधित्वा मयट् प्रत्ययः प्रवर्तते चेत् तदानीम् अत्र काञ्चनी इति रूपं न सिद्ध्यति। काञ्चनमयम् इति रूपं भवति। काञ्चनी इति रूपं भवति इति चेत् अत्र अपवादविषये प्रत्ययविधायक उत्सर्गापवादविषये अपवादयोः विषये प्रवर्तते इति कथनात् क्वचिदपवादविषयेपि उत्सर्गः अभिनिवेशते इति कथनात् अत्र अण् प्रत्ययः भवति, काञ्चनी इति रूपं सिद्ध्यति इति एकं रूपं प्रदर्शयन्ति। एवमेव रामायणप्रयोगोपि सङ्गच्छते। तत्र प्रदीयतां दाशरथाय मैथिली इति अस्ति। दाशरथाय इति प्रयोगः अस्ति। दशरथस्य अपत्यम् इत्यर्थे अत्र तस्यापत्यम् इत्यनेन अण् प्रत्यये दाशरथः इति भवति। तस्य चतुर्थी एकवचनं दाशरथाय इति। वस्तुतः अत्र तस्यापत्यम् इति अण् उत्सर्गः अस्ति। तस्य अपवादः अस्ति अतई इति। अदन्तप्रातिपदिकेभ्यः अपत्यमित्यर्थे ई प्रत्यये एव भवति इति तेन उच्यते। अतः दाशरथिः इत्येव रूपं भवेत्। तथा चेत् दाशरथाय इति न सङ्गच्छते खलु इति चेत् इदानीं क्वचिदपवादविषयेपि उत्सर्गो अभिनिवेशते प्रत्ययविधायके इति कथनात् अत्र अपवाद ई विषयेपि उत्सर्गः अण् प्रत्ययः प्रवर्तते। अतः दाशरथः इति रूपं भवति। तदानीं दाशरथाय इति तस्य चतुर्थी एकवचनं सिद्ध्यति। अतः प्रत्ययविधायके उत्सर्गापवादयोः विषये अयं न्यायः प्रवर्तते इति केचन वदन्ति। प्रत्ययविधायके उत्सर्गापवादयोः विषये प्रवर्तते प्रत्ययविधायके इति कथयामश्चेत् अण् कर्मणि च इति सूत्रभाष्यविरोधः अस्ति इति ग्रन्थकारः वदति। तत्र अण् कर्मणि च इति सूत्रे अण् ग्रहणं ज्ञापकम् इति। कर्मण्यणु इति सूत्रेण सामान्यतः कर्मण्युपपदे अण् प्रत्ययः सर्वेभ्यः धातुभ्यः विहितः। गोदायः वर्जति इत्यत्र गोकर्मणि उपपदे दाधातोः
कर्मण्यन् इत्यनेन अण् प्रत्यये सति गोदा आ इदानीम् आतोयुक्चिण् कृतोः इत्यनेन आकारान्तः अयं धातुः अस्ति अतः युगागमे सति गोदाय्य आ गोदायः इति रूपं भवति। अत्र कर्मण्यन् इति अण् उत्सर्गः अस्ति तस्य अपवादः अस्ति आतोनुपसर्गे कः इति। आतोनुपसर्गे कः इति तस्य अपवादः अस्ति। अपवादश्चेत् इदानीं गोदः इति रूपं भवति कप्रत्यये सति। अपवादकविषयेपि पुनः अण् साधनार्थम् अण् कर्मणि च इति सूत्रे अण् ग्रहणं कृतम्। यदि भवदुक्तरीत्या प्रत्ययविधायके अपवादविषयेपि उत्सर्गः भवति इति अङ्गीकारे अपवादकविषयेपि अण् उत्सर्गः भवत्येव। अतः अण् कर्मणि च इति सूत्रे अण् ग्रहणं पुनः नावश्यकम्। अतः अण् कर्मणि च इति सूत्रे पृथक् अण् ग्रहणं कर्तुः सूत्रकारस्य आशयः कः इति चेत् अत्र अपवादविषये उत्सर्गः न प्रवर्तते भो। न प्रवर्तते चेत् इदानीम् अत्र उत्सर्ग अण् साधनार्थम् अण् ग्रहणम् आवश्यकम् इति सूत्रकारस्य आशयः। यदि भवदुक्तरीत्या तादृशः आशयः यदि भाष्यकारस्य स्यात् तदानीं भाष्यकारः अत्र सूत्रे विद्यमानम् अण् ग्रहणं प्रत्याख्यानम् अकरिष्यत्, परन्तु भाष्यकारेण अपि न प्रत्याख्यातम्। अतः भवदुक्तरीत्या अत्र प्रत्ययविधायके तत्र अपवादविषये उत्सर्गः भवति इति वक्तुं न शक्यते इति। तर्हि इदानीं शङ्का उदेति, तेन काञ्चनी इति रूपं प्रदर्शितं, दाशरथाय इति रूपमपि प्रदर्शितं। तर्हि इदानीम् अत्र काञ्चनी इति रूपस्य दाशरथः इति रूपस्य च सिद्धिः कथम् इति चेत् काञ्चनी इत्यत्र काञ्चनस्य विकारः इति न, काञ्चनेन निर्मिता इत्यर्थे शैशिकः अण् प्रत्ययः तद्धितान्तः शैशिकः अण् प्रत्ययः तदानीं अण्णन्तत्वात् ङीपि काञ्चनी इति रूपं भवति। दाशरथाय इत्यत्र दशरथेन पुनः पुनः स्मृताय इत्यर्थे अत्रापि शैशिकः अण् प्रत्ययः भवति दाशरथः इति। दशरथस्य अपत्यम् इत्यर्थे एतत् प्रयुक्तं भो इति चेत् तथा चेत् आर्षत्वात् अस्य साधुत्वं वक्तव्यं। परन्तु एतावता प्रत्ययविधिविधायके क्वचिदपवादविषयेपि उत्सर्गो अभिनिवेशते इत्यत्र एते रूपे तत्र प्रमाणे इति वक्तुं न शक्यते। तदनन्तरं येन नाप्राप्ते यो विधिरारभ्यते सतस्य बाधको भवति इत्यत्र विद्यमान येन शब्देन किं ग्राह्यं? कारणम् अत्र एवमस्ति, एकं शास्त्रम् अन्यस्य शास्त्रस्य बाधकं भवति इति चेत् एकं शास्त्रम् एकस्य शास्त्रस्य बाधकं भवति वा अथवा स्वविषये यद्यत् प्राप्तं तत्सर्वं बाध्यते वा इति शास्त्रे द्विधा विचारः दृश्यते। बाध्यसामान्यचिन्ता इति बाध्यविशेषचिन्ता इति। प्रकृते बाध्यसामान्यचिन्तायाः विषये वयं विचारं कुर्मश्चेत् येन नाप्राप्ते यो विधिरारभ्यते सतस्य बाधको भवति इत्यत्र विद्यमान येन इति पदेन येन श्वेतरेण इत्यर्थः।
तथा चेत् स्वविषये यद्यत् प्राप्तं तत्सर्वं बाध्यते। यथा अकस्सवर्णे दीर्घः इति दीर्घविधायकं सूत्रम् अस्ति। एतत् सूत्रम् अपवादसूत्रम् अस्ति। कस्य अपवादसूत्रम् अस्ति इति चेत् इदानीं दैत्यारिः इत्यत्र दैत्य अरिः इत्यवस्थायाम् अकस्सवर्णे दीर्घः इत्यनेन सवर्णदीर्घः क्रियते। अत्र गुणस्यापि प्राप्तिः अस्ति। अवर्णात् अचिपरे गुणः एकादेशः भवति इति खलु उच्यते। अतः अत्र गुणस्य प्राप्तिरप्यस्ति। गुणं बाधित्वा सवर्णदीर्घः। अतः गुणशास्त्रस्य सवर्णदीर्घशास्त्रं बाधकशास्त्रं भवति दैत्यारिः इति लक्ष्यविषये। श्रीशः इत्यत्र श्री ईशः इत्यवस्थायां सवर्णदीर्घः क्रियते श्रीशः इति। अत्र श्री इत्यत्र ईकारः इक् अस्ति, ईशः इत्यत्र ईकारः अच् अस्ति। इकः अचिपरे यणादेशः स्यात् इत्यनेन यणादेशः अत्र प्राप्नोति। यणादेशस्यापि बाधकः भवति अकस्सवर्णे दीर्घः इति दीर्घः। अतः स्वविषये यद्यत् प्राप्तं तत्सर्वं बाध्यते इति बाध्यसामान्यचिन्तायाः अकस्सवर्णे दीर्घः इति शास्त्रं गुणशास्त्रस्य यणादेशशास्त्रस्य च बाधकं भवति बाध्यसामान्यचिन्ता इति पक्षस्वीकारे। इदानीं बाध्यविशेषचिन्ता इति अपरः पक्षः अस्ति। अत्र पक्षे न्याये विद्यमान येन इत्यस्य येन लक्षणेन अथवा येन कार्येण इत्यर्थः। अत्र कार्यं प्राप्नोति, तत् कार्य तादृशकार्यबोधकस्य सूत्रस्यैव बाधकं भवति, न तु सामान्यतः तादृशानि सूत्राणि न बाधन्ते, सर्वाणि सूत्राणि न बाधन्ते इति बाध्यविशेषचिन्तापक्षे विशेषः। अत्र अतो गुणे इति सूत्रमस्ति। अपदान्तादकारात् गुणे परतः पररूपम् एकादेशः स्यात् इति अस्य सूत्रस्य अर्थः। रामाः इत्यत्र रामशब्दस्य प्रथमा विभक्ति बहुवचने जस् प्रत्यये जकारस्य चुटु इत्यनेन इत्संज्ञायां लोपे रामा अस् इति स्थिते अकस्सवर्णे दीर्घः इत्यनेन सवर्णदीर्घः प्राप्नोति। अतो गुणे इति अनेन सूत्रेण पररूपं प्राप्नोति। प्रथमयोः पूर्वसवर्णः इत्यनेन अकः प्रथमाद्वितीयोः अचिपरे पूर्वसवर्णदीर्घ एकादेशः स्यात् इत्यनेन पूर्वसवर्णदीर्घः प्राप्नोति। तदा अतो गुणे इति अपवादसूत्रम्। एतद् अकस्सवर्णे दीर्घः इति सूत्रप्राप्तस्यैव दीर्घस्य निषेधः, न तु प्रथमयोः पूर्वसवर्णः इति सूत्रेण प्राप्तस्य पूर्वसवर्णदीर्घस्य निषेधः न भवति। बाध्यविशेषचिन्तां स्वीकृत्य अतो गुणे इति सूत्रेण विधीयमानं पररूपम् अकस्सवर्णे दीर्घः इति सूत्रेण प्राप्तस्य सवर्णदीर्घस्यैव निषेधकं भवति, न तु अपवादः भवति, न तु प्रथमयोः पूर्वसवर्णः इति सूत्रेण प्राप्तस्य। अतः प्रथमयोः पूर्वसवर्णः इत्यनेन पूर्वसवर्णदीर्घः तत्र प्रवर्तते, रामाः इति रूपं सिद्ध्यति। अतः एवं रीत्या बाध्य सामान्यचिन्तापक्षः अस्ति, बाध्य विशेषचिन्तापक्षः शास्त्रे अस्ति। लक्ष्यानुसारात् क्वचित् स्थलेषु बाध्य सामान्यचिन्तापक्षः स्वीक्रियते,